प्रजापतिः प्रजा सृष्ट्वा प्रेणानुप्राविशत्ताभ्यः पुनः सम्भवितुम् नाशक्नोत् सोऽब्रवीदृध्नवदित्स गोमेधः पुनः सञ्चिनवदिति तम् देवाः समचिन्वन्ततो वैतार्ध्रुवनियत्समचिन्वन्तच्छित्यस्य चित्यत्वैर्येवम् विद्वानग्निम् च नुतरुध्नात्येव कस्मैकमग्निश्चीगत इत्याहुरग्निवानसानेति अग्निश्चीयतेऽग्निवानेव भवति कस्मैकमग्निश्चीयत इत्याहुर्देवा वा वेदन्निति वा अग्निश्चीयते विदुरेणम् देवा कस्मैकमग्निश्चीयत इत्याहुर्गृह्यसानेति वा अग्निश्चीयते गृह्येव भवति कस्मैकमग्निश्चीयत इत्याहुः पशुमानसानेति वा अग्निश्चीयते पशुमानेव भवति कस्मैकमग्निश्चीयत इत्याहुः सप्तमा पुरुषा उपजीवानिति वा अग्निश्चीयते त्रयः प्राञ्चस्त्रयः प्रत्यञ्च आत्मा सप्तमगेतावन्त एवैनममुष्मन्लोक उपजीवन्ति प्रजापतिरग्निमचिकीर्षतम् पृथिव्यब्रवीन्न मे यज्ञम् चेक्षसेति माधक्ष्यति सात्वादिदह्यमाना विषविष्येत पापीय भविष्यसीति सोऽब्रवीत् तथा वा अहम् करिष्यामि यथा नादिधक्ष्यतीति स इमामभ्यमृषत् प्रजापतिस्त्वासादयतया देवतयाङ्गिरस्मद्धृवासीतेतीमामेवेष्टकान् कृत्वोपासप्तानदिनाहाय यत्प्रत्यग्निम् चिन्वेतदभिमृशे प्रजापतिस्त्वासादयतया देवतयाङ्गिरस्मद्धृवासीतेतीमामेवेष्टकान् कृत्वोपधत्तेन दिनाहाय प्रजापतिरकामेन प्रजायेति मुख्यमपश्यत्तकम् संवत्सरमपि भस्ततो वेद प्राजायते तस्मात् संवत्सरम् भार्यः प्रैवजायते तम् वसुः ब्रुवन्तर्त्वमजनिष्ठा वयम् प्रजायामः इति तम् वसुभ्यः प्रागच्छत्तन्त्रीण्यस्तेन त्रीणि च शतान्यसृजन् तत्रयस्त्रिगुंशतम् च तस्मात् त्रयम् भार्यः प्रैवजायते तान् रुद्रा ब्रुवन् प्रयोजमजनिध्वम् वयम् प्रजायामः इति सगुम् रुद्रेभ्यः प्रागच्छन्तगुम् षडः अन्यविभरस्तेन त्रीणि च शतान्यसृजन् त्रयस्त्रिगुंशतम् च तस्माक्षरहम् भार्यः प्रैवजायते तानादित्याः ब्रुवन् प्रयोजमजनिध्वम् वयम् प्रजायामः इति तमादित्येभ्यः प्रागच्छन्तम् द्वादशाः अन्यविभरस्तेन त्रीणि च शतान्यसृजन् त्रयस्त्रिगुंशतम् च द्वादशाहम् भार्यः प्रैवजायते तेन वैते सहस्रमसृजन्तो खागम् सहस्रतमीम् जगेव मुख्यगम् सहस्रम् वेद प्रसहस्रम् वसूनाप्नोति यजुषा वा एषा क्रियते यजुषा पच्यते यजुषा विमुच्यते यजुकाला वा एषैतर्हि यातयामीतान पुनः प्रयुज्येत्यावरग्ने यक्ष्वाहि ये तव यक्ष्वाहि देवभूतमातुम् इत्युखायाञ्जुहोदितेनैवैनाम् पुनः प्रयुङ्क्ते तेनायातयाम् नीयो वा अग्नियोग आगते युनक्तियुङ्क्ते युञ्जानेष्वग्ने यक्ष्वाहि ये तव यक्ष्वाहि देवभूतमागुम् इत्याहैषवाग्नेर्योगस्तेनैवैनम् युनक्ति युङ्क्ते युञ्जाने स ब्रह्मवादिना वदन्तिन्यम् अग्निश्चेतव्या उत्ताना इति वयसाम् वारेण प्रतिमया जीयते यदग्निर्गण्यम् चञ्चुनया पृष्ठतयेन माहुदयरिच्छेयुत्तानम् न पतिकम् शक्नुयात् सुवर्ग्योऽस्य स्यात् प्राचीनमुत्तानम् पुरुषधीर्णोपदधादिमुखतयेवैन माहुदयरिच्छन्ति नोत्तानम् चिनुते सुवर्ग्योऽस्य भवति सौर्याजहोति चक्षुदेवास्मिन् प्रतिदधादिद्विर्जहोति द्वेहि चक्षुषेकमान्याजहोति मानकम् हिरकृष्णमध्ये देवासास्त्रिज्ञप्तासन्ते वामम् वसुसन्यतसत तद्देवा वामभृता वृञ्जत तद्वामभृतो वामभृत्वम् यद्वामभृतमुपदधाति वाममेव तजापसु यजमानाभ्रातुर्यस्य वृन्दे हिरण्यमूर्ध्ने भवति ज्योतिर्वे हिरण्यम् ज्योतिर्वामम् ज्योतिषैवास्य ज्योतिर्वामम् वृन्दे द्वियजुर्भवति प्रतिष्ठित्यै
आपो वरुणस्य पत्न्या सन्ताग्निरभ्यध्यायत्ताः समभवत्तस्य रेतः परापदत्तदियमभवद्यद्वितीयम् परापदत्तदसामभवदियम् मे विराडसो स्वराज्यद्विराजा उपदधाति मे एवोपधत्ते यद्वा असौ रेतस्सिञ्चति तस्याम् प्रतिष्ठति तत्प्रजायते तावोषधयो वीरतो भवन्ति ता अग्निरत्य एवम् वेद त्रैव जायते नादो भवति यो तस्मै स्यात् प्रथमायाम् तस्य जित्या मुखे पदध्यादिमे एवास्मै समीतेने तस्सिञ्चतो यस्सिक्तरेता स्यात् प्रथमायाम् तस्य जित्यामन्यामुपदध्यादुत्तमायामन्यागम् रेत एवास्य सिक्तमाभ्यामुभयतः परिगृह्णादिहम् वत्सरन्न कञ्चन प्रत्यवरोहेन्न हि मे कञ्चन प्रत्यवरोहतस्तदेनयोर्भृतयो वा अपशीर्षाणमग्निम् च नुते अपशीर्षामुष्मिल्लोके भवति यस्य शीर्षाणम् च नुते तशीर्षामुष्मिल्लोके भवति चित्तम् जुहोऽभिमनसा हृतेन यथा देवा इहागमन्वीजुहोत्रादृतावृतः समुद्रस्य वयिनस्य पद्मम् जुहोति विश्वकर्मणे विश्वाहावर्त्यकम् हविरिति स्वयमादुर्नामुपधाय जुहोत्येतद्वा अग्नेः शिरस्य शीर्षाणमेवाग्निम् च नुते शीर्षामुष्मिल्लोके भवति यगेवम् वेद सुवर्गाय वा लोकाय जीयते यदग्निस्तस्य यद यथा पूर्वम् क्रियते सुवर्गमस्य तत्सुवर्ग्योऽग्निश्चितिमुपधायाभिमृशे चित्तमचित्तिम् च न वद्मि विद्वान् पृष्ठेव वीतावृजिना च मर्यान् दाये च न स्वपत्यायते वदिलिञ्चला स्वादिमनुष्येति यथा पूर्वमेवैनामुपधत्ते प्राञ्चमेनम् च नुते सुवर्ग्योऽस्य भवति विश्वकर्मादिशाम् पतिः सनः पशून् पादसोऽस्मान् पादस्त्वेनः प्रजापति रुद्रो वरुणोऽग्निर्दिशाम् पतिः सनः पशून् पादसोऽस्मान् पादतस्मै नमयेता वै देवता एतेषाम् पशूनामधिपतयस्ताभ्यो वागेष आमृश्चते यः पशुशीर्षाण्युपदधाति हिरण्येष्टकामुपदधात्येताभ्यदेव देवताभ्यो नमस्करोति ब्रह्मवादिनो वदन्त्यग्नौ ग्राम्यान् पशून् प्रदधाति शुचारण्यानर्पयति किम् तदमुच्यगौषधीति यद्धिरण्येष्टका उपदधात्यमृतम् वै हिरण्यमृतेनैव ग्राम्येभ्यः पशुभ्यो भेटजङ्करोलिनैहानैनस्य प्राणो वै प्रथमा स्वयमादृण्णाभ्यानो द्वितीया प्राणस्तृतीयानुप्राण्यात् प्रथमा स्वयमादृण्णामुपधाय प्राणेनैव प्राणगम् समर्थयति व्यन्यात् द्वितीयामुपधाय व्यानेनैव व्यानगम् समर्थयत्यपान्यात् तृतीयामुपधाय पानेनैव पानगम् समर्थयत्यथो प्राणेरेवैनगम् समिन्धे भूर्भुवः सुपरिति स्वयमादृण्णामुपदधाति मे वै लोकास्त्वयमादृण्णा एताभिः खलु वै व्याहतेभिः प्रजापतिः प्राजायत यदेताभिर्व्याहतेभिः स्वयमादृण्णा उपदधाति मानेव लोकानुपधायेषु लोकेष्वधिः प्रजायते प्राणाय व्यानाय पानाय वाचे त्वाचक्षुषे त्वादया देवदयाङ्गिरस्मद्ध्रुवासीदाग्निना वै देवा सुवर्गम् लोकमजिगागुम् सन्तेन पतितुन्नाशक्नुवन्तकेताष्टदस्यस्त्रयमादृण्णा अपश्यन्ता दिक्षोपादधतेन सर्वदश्चक्षुषा सुवर्गम् लोकमायन यच्छदस्त्रस्वयमादृण्णा दिक्षोपदधाति सर्वदश्चक्षुषैव तदग्निना यजमानः सुवर्गम् लोकमेति अग्नायाहि वेदय इत्याहात्मदैवैनमग्निम् दूतम् वृणेमः इत्याहोत्रैवैनम् वृणेतेऽग्निनाग्निः समिध्यत इत्याह समिन्धगेवैनमग्निर्वृत्राणि जङ्घन इत्याह समिद्धगेवास्मिन्निन्द्रियम् दधात्यग्ने स्तोमम् मनामः इत्याह मनुत एवैनमेतानि वा अह्नागौ रूपाण्यन्वहमेवैनम् चिनुते वाह्नागौ रूपाणि लुन्धे ब्रह्मवादिनो वदन्ति कस्मात् सत्याध्यातयाम्ने रण्यायिष्टगायातयाम्ने लोकम् प्रणेत्यैन्द्राग्नेः बृहस्पत्ये ब्रूयादिन्द्राग्नेः हि देवानाम्
बृहस्पतिश्चायात्रयामानोऽनुचरवती भवत्यजामित्वायानुष्टुभानुचरत्यात्मा वै लोकम् प्राणो नृष्टुतस्मात् प्राणः सर्वाण्यङ्गान्यनुचरति अस्य सोदोहसैत्यातस्मात् पर्षिपर्षितः सोमग्श्रेणन्ति प्रश्ने इत्याहान्नम् वै पुष्ण्यन्नमेवावरुन्धेऽर्को वा अग्निर्कोऽन्नमन्नमेवावरुन्धे जन्मन् देवानाम् विशस्पृष्पारोचने दिव इत्याहेमानेवास्मै लोकान् ज्योतिष्पदः करोति यो वाजिष्टकानाम् प्रतिष्ठाम् वेद प्रत्येपतिष्ठति गया देवतयाङ्गिरस्पध्रुवासीदेत्याहैषा वाजिष्टकानाम् प्रतिष्ठाय एवम् वेद प्रत्येपतिष्ठति स्वर्गाय वा एष लोकाय चीयते यदग्निर्वज्रकेकादशिनी यदग्नावेकादशिनीम् वज्रेणैनकम् सुवर्गाल्लोकादन्तर्दध्याद्यन्न मिळयात् सुरभिः पशून्व्यर्थयेदेकयूपम् विनोदिनैनम् वज्रेण सुवर्गाल्लोकादन्तर्दधादिनः सुरभिः पशून्यर्थयति विवाहेषगिन्द्रियेण वीर्येणभ्यतेयोऽग्निम् चिन्वन्नधिक्रामत् इन्द्रियत्राक्रमणम् प्रदेष्टकामुपदध्यान्नेन्द्रियेण वीर्येण व्यध्यते रुद्रो वा येषस्य तिस्रशरव्याः प्रतीतिरस्य नो चेताभ्यो वा येषावृश्यते योऽग्निम् चिनुते किञ्चित्वा धर्मवयाजितम् ब्राह्मणाय दद्यात्ताभ्य एव नमस्करोत्यथोताभ्य एवात्मानम् निष्क्रीणीते युक्ते रुद्रपुरोधनस्तद्वातो अनुवादुते तस्मै ते रुद्रसंवत्सरेण नमस्करोमि यत्ते रुद्रदक्षिणाधनस्तद्वातो अनुवादुते तस्मै ते रुद्रवैवत्सरेण नमस्करोमि यत्ते रुद्रपश्चाद्धनस्तद्वातो अनुवादुते तस्मै ते रुद्रेदावत्सरेण नमस्करोमि यत्ते रुद्रोत्तराद्धनस्तद्वातो अनुवादुते तस्मै ते रुद्रेदुवत्सरेण नमस्करोमि यत्ते रुद्रोपरिधनस्तद्वातो अनुवादुते तस्मै ते रुद्रवत्सरेण नमस्करोमि रुद्रो वा येनैरग्निः स यथा व्याघ्रः क्रुद्धस्तिष्ठत्येवं वा येन एतैः सञ्चितमेतैरुपतिष्ठते नमस्कारैरेवैनकं शमयति येऽग्नयः पुरेष्या प्रविष्टाः पृथिवीमनो एतान् नमस्कृत्तमः प्रणो जीवादवे सुवा आपन्त्वाग्ने मनसापन्त्वाग्ने तपसापन्त्वाग्ने दीक्षयापन्त्वाग्ने उपसद्भिरापन्त्वाग्ने सुत्वयापन्त्वाग्ने दक्षिणाभिरापन्त्वाग्ने प्रभृसेनापन्त्वाग्ने वशयापन्त्वाग्ने स्वकाकारेणेत्याहैषा वा अग्नेराप्यस्त्वयैवैनमाप्नोति गायत्रेण पुरस्तादुपतिष्ठते प्राणमेवास्मिन् दधाति बृहत्प्रसन्धाभ्याम् पक्षावोदयेवास्मिन् दधातृतस्थायज्ञायज्ञेन पुच्छमधुष्वेव प्रतिष्ठति पृष्ठैरुपतिष्ठते तेजो मे पृष्ठानि तेजयेवास्मिन् दधाति प्रजापतिरग्निवसृजतसोऽस्मात् सृष्टः परागैः तं वारवन्ती येनावारयतद्वारवन्ती यस्य वारवन्ती यत्वग्निः शैतेन शैति अकुरुतश्चैतस्य शैतत्वं यद्वारवन्ती येनोपतिष्ठते वारयत एवैनग्निः शैतेन शैति कुरुते प्रजापते हृदयेनापि पक्षम् प्रत्युपतिष्ठते प्रेमाणमेवास्य गच्छति प्राच्यात्त्वा साधयामि गायत्रेण छन्दसाग्निना देवतयाग्नेः श्रेष्ठाग्नेः शिरौपदधामि दक्षिणया साधयामि त्रैष्टुभेन छन्दसेन्द्रेण देवतयाग्नेः पक्षेनाग्नेः पक्षमुपदधामि प्रतीच्या साधयामि जागतेन छन्दसामित्रा देवतयाग्नेः पुच्छेनाग्नेः पुच्छमुपदधाम्यानुष्टुभेन छन्दसामित्रा वरुणाभ्याम् देवतयाग्नेः पक्षेनाग्नेः पक्षमुपदधाम्योर्भयात्वा
दिशा साधयामि पान्तेन छन्दसा बृहस्पतिना देवतयाग्नेः पृष्ठेनाग्नेः पृष्ठमुपदधामि यो वा अपात्मानमग्निम् चिनुते पात्मामुष्मिल्लोके भवति यः सात्मानम् चिनुते सात्मामुष्मिल्लोके भवत्यात्मेऽत्रका उपदधाति एषा अग्नेरात्मा सात्मानमेवाग्निम् चिनुते सात्मामुष्मिल्लोके भवति य एवम् वेद अग्नमुदधेयादयशुर्यवानामतयानामृडदस्यास्तेन मस्तस्यास्तवजीवन्तो भूयास्माग्नेदुद्धगत्यगिगुंशिलवन्ययादयशुर्यवानामतयानामृडदस्यास्तेन मस्तस्यास्तवजीवन्तो भूयास्तवञ्जवारेतेऽग्नयो यच्चितयमुदधिरेव नाम प्रथमो रुद्रो द्वितीयो गह्यस्तृतीयः किगुंशिलश्च रुच्छोमन्यः पञ्चमस्तेभ्यो यदाहुतेर्नजुयालध्वर्यम् जगजमानम् च प्रदहे योग्यदेता आहुतेर्जहोतिभागधेनैवैनाम् शमयति नार्यमार्चत्यध्वर्यम् न यजमानो वाङ्महाधन्वसोः प्राणोऽक्षोश्चक्षुः कर्णयोः श्रोत्रम् बाहुवोर्बलमूर्वोरोजोरिष्टा विश्वाण्यङ्गानि तनोस्तनुवामे नमस्ते स्तमामाहिकम् सेलपवागे तस्मात् प्राणाक्रामन्दियोन्मन्नधिक्रामति वाङ्माहुन्नसोः प्राण इत्याह प्राणानेवात्मम् धत्ते यो रुद्रो अग्नौ यो अप्सुयोर्धीर्यो रुद्रो विश्वाभुवना विवेश तस्मै रुद्राय नमो अस्त्वाहुतिभागा वा अन्ये रुद्रा हविर्भागा अन्ये रुद्रीयगम् भूत्वा गावेधुकम् चरुमेतेन भागधेयेनैवैनकम् समयति तस्य रुद्रीयकम् हुरमित्याहुर्यश्चैतदग्नौ क्रियत इति वसवस्त्वा रुद्रे पुरस्तात्पान्तपितरस्त्वा यमराजानः पितृभिर्दक्षिणतः पान्त्वादित्यास्त्वा विश्वे देवैः पश्चात्पान्त्युद्युदानस्त्वा मारुतो मरुद्भिरुत्तरतः पातु देवास्त्वेन्द्रज्येष्ठा वरुणराजानोधस्ताच्चोपरिष्टाच्च पान्तुलवागेतेन भूतो न मेभ्यो न प्रोक्षितो यतेन मदः प्राचीनम् प्रोक्षति यत्सञ्चितमाज्येन प्रोक्षति तेन भूतस्तेन मेभ्यस्तेन प्रोक्षितः समीचीनामाधिप्राचीचित्तस्यास्त्यग्निरधिपतिरसितो रक्षिताश्चाधिपतिर्यश्च गोप्तादाभ्यान्नमस्तौ नो मृणेतान्तेयम् दुष्मो यश्च नो द्वेष्टितम् भाञ्जम्भेदधाम् योजस्विनीनामादिदक्षिणायुक्तस्यास्त्रैन्द्रोऽधिपतिप्रदागुः प्राचीनामादिप्रतीचीयुक्तस्यास्त्रे सोमोऽधिपतिस्वजोऽवस्थावानामा युक्तस्यास्ते वर्णोऽधिपतिस्थिरष्टराजनधिपत्नीनामाधिबृहतेयुक्तस्यास्ते बृहस्पतिरधिपतिश्वित्रो वशिनीनामाधीयम् दिक्तस्यास्ते यमोऽधिपतिः कल्माषग्रीवो रक्षितायश्चाधिपतिर्यश्च गोक्तादाभ्यान्नमस्तौ नो मृणयतान्तेयम् दुष्मो यश्च नो द्वेष्टितम् भाण्डम् भेदधाम्येतावै देवता अग्निम् चितकम् रक्षञ्चिताभ्यो यदाहुतेर्नजुयादध्वर्यम् च यजमानम् च ध्याये योग्यदेता आहुतेर्जहोतिभागधेयेनैवैनाम् शमयति नार्यमार्चत्यध्वर्यम् न यजमानो हेतयो नामस्थतेषाम् वः पुरोग्रहाग्निर्वैषवस्तयोर्लिम्पानामस्थतेषाम् वो दक्षिणाग्रहाः पितरो वैषवः सकलो वज्रिणो नामस्थतेषाम् वः पश्चाद्ग्रहाः स्वप्नो वैषवो गह्वरोऽवस्थावानो नामस्थतेषाम् उत्तराग्रहापो वैषवस्तमुद्रोऽधिपतयो नामस्थतेषाम् उपरिग्रहा वर्षम् वैषवोऽवस्वान् द्रव्यानामस्थपार्चिवास्तेषाम् वैहग्रहा अन्नम् वैषवो निमिषो वातनामन्देभ्यो वो नमस्तेनामृणयततेयम् दृष्टो यश्च नो द्वेष्टितम् भोजम् भेदधामि हुतादो वा अन्ये देवा अहुतादोऽन्येतानग्निचिदेवो भयान् प्रेणानि लब्धामुधुमिश्रेणैता आहुतेर्जहोतिभागधेयेनैवैनान् प्रेणात्यसो कल्वा वरिष्ठगा वै देवा अहुतादयत्तनपरिक्रा
कामञ्जुहोत्यपरिवर्गमेवैनान् प्रीणादेमग्रस्तनमोर्जस्पन्दन्धयापाम् प्रप्यातमग्नेरस्य मध्ये उत्सञ्जुषस्तमधुमन्तमूर्वसमुद्रियगम् सदनमाविशस्वान् यो वा अग्निम् प्रयुज्य न विमुञ्चति यथाश्वो युक्तो विमुच्यमानः क्षुध्यन् पराभवत्येवमस्याग्निः पराभवतिकम् पराभवन्तम् यजमानो न पराभवति सोऽग्निम् चित्वा लोक्षो भवतीमग्रस्तनमोर्जस्पन्दन्धयापामित्याज्यस्य पूर्णागसृजञ्जुहोत्तेष वा अग्नेर्विमोको विमुच्यैवास्मान्नमपि दधाति तस्मादाहुर्यश्चैवम् वेदयश्च तथायगम् हवै वाजेसहितो दधातेत्यग्निर्वामवाजेतमेव प्रीणाति सगेणम् प्रीतः प्रीणाति वशीयान् भवति इन्द्रायराज्ञसूकरो वरुणागराज्ञे कृष्णो यमागराज्ञनिश्चरणभागराज्ञे गवयशार्दोलागराज्ञे गौरः पुरुषराजाय मर्कणः क्षिप्रश्चेनस्य वर्तिकालीलङ्गोः कृमिस्वमस्य राज्ञः कुरुङ्गः सिन्धोः शिगुंशुमानो हिमवतो हस्ति मयुः प्राजापत्यमूलो हलेक्ष्णामृषदगंशस्ते धातुः सरस्वत्ये शारिश्चेता पुरुषमा सरस्वते सुखश्चेतः पुरुषमागारण्यो जोनकुलश्च काते पौष्णावाचे क्रौञ्चः अपमान्नत्रे यशो नाक्रोमकरः कुलीकयस्ते कूपारस्य वाचे पैङ्गराजो भगाय कुशीतक आतीवा असोदर्विदाते वा दिव्यासिभ्यश्चक्रवाकः बलायाजकर आकुस्पृजया शयण्डकस्ते मैत्रामृत्यवे सितो मन्यवे स्पदः कुम्भेन सः पुष्करधातो लोहितायस्ते त्वाष्ट्राः प्रतिश्रुत्कायैवाहसः पुरुषमृगश्चन्द्रमसे गोधाकालकालार्वाधारस्ते वनस्पतीनामेऽन्यह्ने कृष्णो रात्रियैभिकः क्ष्मिङ्गानीरसेऽस्मेतेर्यम्ने धातुः कर्कटः सौरे पराकश्चो मयूरश्चेनस्ते गन्धर्वाणाम् वसूनाम् कपिञ्चलो रुद्राणाम् तित्यरी रोहित्कुण्डलाजी गोलत्विगाता अप्सरसामरण्याय सुर्मलः वृषदो वैश्वदेवः पित्वान्यम् गुक्कशस्तेन मद्या अन्यवापोऽर्धमासानाम् मासाम् कश्यपः क्वयः पुटरुद्धात्यौ हस्ते सिने बाल्ये बृहस्पतये शित्पुटः शका भूमि पान्तः कसोमान् चेलवस्ते पुतृणामृतोनाम् शका संवत्सराय लोपाकपोतमुलोकश्च सस्तेनैरृता कृगवागुस्सावित्रः पुरोरौद्रः कृगनादः शकुनः पिप्पगाते शरव्याये हरिणो मारुतो ब्रह्मणे शार्गस्तरक्षकृष्णस्वागतरक्षो गर्जभस्तैतरजनानामग्नगे धूक्ष्णा अरजान्दरक्षमुद्रो मद्गः प्लवस्ते वामदित्रेहगम् ससाचिरिन्द्राण्ये जागर्धस्यति कक्षीवान्ते दिव्याद्यावापृथिव्याः स्वामिने सुपर्णः पाद्यन्याहगुंसवृको वृषतगुंसस्त ऐन्द्रा अपामुद्रोऽन्ये लोपादस्थिगुंहो न कुलो व्याघ्रस्ते महेन्द्राय कामाय परस्वान् आज्ञेयः कृष्णग्रीवः सारस्वती मेषे बभ्रः सौम्यः पौष्णः श्यामस्य पृष्ठो बृहस्पत्यः शिल्पो वैश्वदेव ऐन्द्रारुणो मारुतः कल्माण ऐन्द्राग्नः सगंहितो धोरामः सावित्रो वारुणः पेत्वः अश्वस्तो परोगो मृगस्ते प्राजापत्या आग्नेयो कृष्णग्रीवौ पात्रौ लोमसठौ शिलिपृष्ठौ बृहस्पत्यौ धात्रे विषोदरः सौर्यो फलक्षः पेत्वः अग्नयेनीकवते रोहिताञ्जनड्वानधो रामो सावित्रो पौष्णौ रजतनाभि वैश्वदेवोऽपि शङ्गौ तो परो मारुतः कल्माणाग्नेयः कृष्णो यः सारस्वती मेजे वारुणः कृष्णयेकशिजिपात्पेत्वः ॐ हिरण्यवर्णाश्वजयः पावकायासु जातः कश्यपो यास्मिन्द्रः अग्नेया गर्भम् दधिरे विरूपास्तानावश्यज्ञस्यो न भवन्तो यासागम् राजा वरुणो याति मध्ये सत्यानते अवपश्यन् जनानाम्
मधुश्रुतश्रुतयोगाः पावकास्तानावश्यग्रस्यो न भवन्तु यासाम् देवादिविकृण्वन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति याः पृथिवीम् पयसोन्दन्ति शुक्रास्तानावश्यग्रस्यो न भवन्तु शिवेन मा चक्षुषा पश्यतापश्यवया तनुवोपस्पृशतत्वजम् मे सर्वागम् अग्ने गौरः सुषतो हुमे भोमयवच्चोपरवोजो निधत्ता यततः सम्प्रयतेरहावनदताहते तस्मादानद्यो नाम स्थतावो नामानि सिन्धवः यत्रेषितावरुणेन ताः श्रीभगम् समवल्गता तदाप्नो इन्द्रो मोयतेस्तस्मादापो अनुस्थना अपगामग्रस्यन्दमाना अवेवरत ओहिकम् इन्द्रो वश्यक्तिभिर्देवेस्तस्माद्वार्नामवोहितम् एको देवो अप्रतिष्ठत्स्यन्दमाना यथा वशम् उदानिर्महेर्यतस्मादुदगमुच्यते आपो भद्राघृतमिताप आसुरग्ने लोमो बिभ्रत्यापयिताः परङ्गमामा प्राणेन सह वर्चसा गण् आयुत्पश्याम्युतवासुनोम्यामाघोषो गच्छति वाङ्नासाम् मन्ये भेजानो अमृतस्य तर्हि हिरण्यवर्णा अदृपय्यनावः आपोहिष्ठावयो भुवस्तानपूर्जे तथातना महेरणाय चक्षुषे यो वः शिवतमोरसस्तस्य भाजयते हनः उशतेरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथा आपो जनेथा जनः दिविश्रयस्वान्तरिक्षे यतस्वपृथिव्या सम्भव ब्रह्मवर्चसमसिद्ब्रह्मवर्चसा यत्त्वा अपाङ्ग्रहान् गृह्णात्येतद्वावलाजसूर्यज्ञदेते ग्रहाः समोऽग्निर्वरुणसमो राजसूयमग्निसमश्चित्यस्ताभ्यामेव सूयतेऽथो उभावेव लोकामभिजयति यश्च राजसूर्येणे जानस्य यश्चाग्निच आपो भवन्त्यापो वा अग्नेर्भ्रातृव्यायदपोऽग्नेरधस्तादुपतथादिभ्रातृव्याभिभूते भवत्यात्मना स्य भ्रातुर्यो भवत्यमृतम् वा आपस्तस्मादभ्यवदान्तमभिषिञ्चन्ति नार्पिमार्च्छति सर्वमायुरेति यस्यैता उपधीयन्ते यमुचैना एवम् वेदान्नम् वा आपः पशव आपोऽन्नम् पशवोऽन्नादः पशुमान् भवति यस्यैता उपधीयन्ते यमुचैना एवम् वेद द्वादश भवन्ति द्वादशमासाः संवत्सरः संवत्सरेणैव अन्नमवरुन्धे पात्राणि भवन्ति पात्रे वा अन्नमद्यते सयोन्येवान्नमवरुन्ध आद्वादशात् पुरुषादन्नमद्यसो पात्राच्छिद्यते यस्यैता उपधीयन्ते यौजैना एवम् वेद कुम्भाश्च कुम्भेश्च मिथुनानि भवन्ति मिथुनस्य प्रजाते प्रजया वसुभिर्मिथुनैर्जायते यस्यैता उपधीयन्ते यौजैना एवम् वेद शुक्वाग्निस्वाधर्यमानम् प्रजाश्रुचार्पयति यदपमुपदधादिशुमेवास्य समयति नार्तिमाच्छत्यध्वर्यन्न यजमानः शाम्यन्ते प्रजायत्रेता उपधीयन्ते वाम् वा एतानि हृदयानि यदेता आपो यदेता अपमुपदधाति दिव्याभिरेवैनाः सकुंसवर्षकः पर्जन्या भवति यो वा एता सामायतनम् क्लृप्तिम् वेदायतनवान् भवति कल्पते स्मानुचेतमुपदधात्येतद्वा आसामायतनमेधागत्यन्य एवम् वेदायतनवान् भवति कल्पते स्मै द्वन्द्वमन्या उपदधाति चतस्रो मध्ये धृत्या अन्नम् वायुष्टकायेरत्कलु वै साक्षादन्नय्यतेन चतुर्यतेन चतमुपदधाति साक्षादेवास्मा अन्नमवरुन्धे मध्यत उपदधाति मध्यत एवास्मा अन्नम् दधाति तस्मान्मध्यतोऽन्नमद्यते बृहस्पत्यो भवति ब्रह्म वै देवानाम् बृहस्पतिर्ब्रह्मणैवास्मा अन्नमवरुन्धे ब्रह्मवर्चसमधि ब्रह्मवर्चसा यत्वेत्याह तेजस्वी ब्रह्मवर्चसी भवति यस्यैष उपधीयते यौजैनमेवम् वेद
भूतेष्टका उपदधात्यत्रात्र वै मृत्युर्जायते यत्र यत्रैव मृत्युर्जायते तत एवैनमवयजते तस्मादग्नियत्सर्वमायुरे सर्वे यस्य मृत्युवो वेष्टास्तस्मादग्निचिन्नाभिजलितमे प्रत्यगेणमभिचारस्तृणुते सूयते वाघेणयोऽग्निञ्चिनुते देवसुतामेतानि हवेगुंसि भवन्त्येतावन्तो मे देवानागुं समास्तगेवास्मै समान् प्रयच्छन्ति तगेन गुंसुवन्ते सवोऽग्निर्वरुणसवो राजसूयम् ब्रह्म समश्चित्यो देवस्य त्वादमितः प्रसवयित्याहजमितः एवैनम् ब्रह्मणा देवताभिरभिषिञ्जत्यन्नस्याभिषिञ्जत्यन्नस्यावलब्धे पुरस्तात् प्रत्यञ्जमभिषिञ्जति पुरस्ताद्धिप्रदेशेन मन्नमद्यते शीर्षताभिषिञ्जति शीर्षताख्यन्नमद्यतामुखादन्वस्रावयति मुखत एवास्मान्नाद्यन्द्रधात्यज्ञस्वासाम्राज्येनाभिषिञ्जामीत्याहैषवाग्नेः समस्ते नैवैनमभिषिञ्जति बृहस्पते स्वासाम्राज्येनाभिषिञ्जामीत्याह ब्रह्म वै देवानाम् बृहस्पतिर्ब्रह्मणैवैनमभिषिञ्जति इन्द्रस्य स्वासाम्राज्येनाभिषिञ्जामीत्याहेन्द्रियमेवास्मिन्नुपरिष्टात् दधात्येतद्वैराजसो यस्य रूपञ्ज एवम् विद्वानग्निम् च नुत बुभावेव लोकामभिजयति यश्च राजसूयेन जानस्य यश्चाग्निशित इन्द्रस्य सुखवानस्य दशेन्द्रियम् वीर्यम् बलापदत्तद्देवाः सौत्रामन्यासमभरन् सूर्यदेवावेशयो किञ्चिदुते किञ्चित्वा सौत्रामन्याभिजयतेन्द्रियमेव वीर्यगम् सम्भृत्यात्मन् धत्ते सजोरब्दो यावभिः सजोरुषा अरुणेभिः सजोः सूर्यकेतशेन सजोषामस्मिनाथकम् सोभिः सजोरग्निर्वेश्मानलगिलाभिर्घृतेन स्वाहा संवत्सरो वा अब्दो मासा अया वा उषा अरुणी सूर्यकेतशगिमे अश्विना संवत्सरोऽग्निर्वेश्मानलः पशवगिना पशवो घृतकम् संवत्सरम् पशवो न प्रजायन्ते संवत्सरेणैवास्मै प्रजनयति दर्भस्तम् वेजहोति यद्वा अस्यामृतम् यद्वीर्यम् तद्दर्भास्तस्मिन् जहोति प्रैव जायते नातो भवति यस्यैवम् जुह्वत्तेता वै देवता अग्नेः पुरस्ताद्भागास्ता एव प्रीणात्यथो चक्षुरेवाग्नेः पुरस्तात् प्रजिदधात्यनन्तो भवति एवम् वेदापो वा इदमग्रे सलिलमासेत् स प्रजापतिः पुष्करपर्णे वातो भूतो लेलायत्स प्रतिष्ठान्नाविन्दशयेतदपाङ्कुलायमपश्यत्तस्मिन्नग्निमचुनुदधिगमभवत्ततो वै स प्रत्यतिष्ठद्याम् पुरस्तादुपादधात् तच्छिरो भवत्सा प्राचीदिज्ञाम् दक्षिणत उपादधात् स दक्षिणः पक्षो भवत्सा दक्षिणादिज्ञाम् पश्चादुपादधात् तत्पुच्छमभवत्सा प्रदेशेदिज्ञामुत्तरत उपादधात् स उत्तरः पक्षो भवत्सोदिज्ञामुपरिष्टादुपादधात् तत्पृष्ठमभवत्सोऽर्भादिगियम् वा अग्निः पञ्चेष्टकस्तस्माद्यजस्याम् कणन्त्यभेष्टकाम् क्रन्दन्त्यभिशर्करागम् सर्वा वा इयम् वयोभ्यो नक्तम् दृशेदेप्यते तस्मादिमाम् वयागम् जनक्तन्नास्यादते एवम् विद्वानग्निम् च नुते प्रत्येपतिष्ठत्यभिदिशो जयत्याग्नेयो वै ब्राह्मणस्तस्मात् ब्राह्मणाय सर्वासु दिक्षर्थुकस्मामेव तद्दिशमन्वेत्यपाम् वा अग्निः कुलायन्तस्मादापोऽग्निगुंहारुकाः स्वामेव तद्योनिम् प्रविशन्ति संवत्सरमुख्यम् भृत्वा द्वितीये संवत्सर आग्नेयमष्टाकपालम् निर्वभेदैन्द्रमेकादशकपालम् वैश्वदेवम् द्वादशकपालम् भारहस्पत्यञ्चलम् वैष्णवन्त्रिकपालम् तृतीये संवत्सरे भिषिता विजयतयषष्टाकपालो भवत्यष्टाक्षरा गायत्र्याग्नेयम् गायत्रम् प्रातः सवनमेव तेन दाधार गायत्रीम्
छन्दो यदेकादशकपालो भवत्येकादशाक्षरात् त्रिष्टुकैन्द्रम् त्रैष्टुभम् माध्यन्दिनकम् सवनम् माध्यन्दिनमेव सवनम् तेन दाधारत्रिष्टुभम् छन्दो यद्वादशकपालो भवति द्वादशाक्षरा जगति वैश्वदेवम् जागतम् तृतीयसवनम् तृतीयसवनमेव तेन दाधार जगतीम् छन्दो यद्बारहस्पत्यश्चतुर्भवति ब्रह्म वै देवानाम् बृहस्पतिर्ब्रह्मैव तेन दाधार यद्वैष्णवस्त्रिकपालो भवति यज्ञो वै विष्णुर्यज्ञमेव तेन दाधार यत्तृतीये संवत्सरे भिजितागिजतेभिजित्ते यत्संवत्सरमुख्यम् विभक्तिममेव तेन लोकव्यस्पृणोति यद्वितीये संवत्सरे किञ्चिदुतेऽन्तरिक्षमेव तेन स्पृणोति यत्तृतीये संवत्सरे यजतेमुमेव तेन लोकव्यस्पृणोत्येतम् वै परहाट्नारः कक्षीभागम् औषजो वेदः व्यस्रायधस्प्रसरस्य पौरुषस्य प्रजाकामानचिन्वतो वेदे सहस्रकम् सहस्रम् पुत्रानविन्दम् प्रथये प्रजगा पशुभिस्ताम् मात्रामाप्नोति यान्ते गच्छति एवम् विद्वानेतमग्निम् चिनुते प्रजापतिरग्निमचुनुजसक्षुरपविर्भूत्वादिष्ठत्तम् देवा बिभ्यतो नोपायन्ते छन्दोभिरात्मानम् चादयित्वोपायन्तच्छन्दसाम् छन्दस्तम् ब्रह्म वै छन्दागुम् जग्ब्रह्मण एतद्रूपम् यत्कृष्णाजिनम् काष्णीकुपानः उपमुञ्चते छन्दोभिरेवात्मानम् चादयित्वाग्निमुपजरत्यात्मनोहिकम् सागे देवनिधिर्वागेष निधीयते यदग्निरण्ये भावे निधिमुक्तम् बिन्दन्ति न वा प्रतिप्रजानाद्युखामाक्रामत्यात्मानमेवाधिपान् कुरुते गुप्त्या अथो खल्वाहुर्नाक्रम्येति नैरृत्यखायदाक्रामेण्यर्त्यात्मानमविदध्यात् तस्मान्नाक्रम्या पुरुषशीर्षमुपदधाति गुप्त्या अथो यथा ब्रूयादेतन्मे गोपायेति तादृगेव तत्प्रजापतिर्वा अथर्वाग्निरेव दध्यङ्गाथर्वणस्तस्येष्टगास्ताङ्गेतकम् हवावदृशिरभ्यनो वाचेन्द्रो दधी च अस्थभिरितिगिष्टकाभिरग्निम् चिनोदिधात्मानमेवाग्निम् चिनुतेतात्मा मुष्कुल्लोके भवति य एवम् वेद शरीरम् वा एतदग्नेर्यच्चित्य आत्मा वैश्वानरो यच्चिते वैश्वानरम् जुहोति शरीरमेव सङ्गस्कृत्याभ्यारोहति शरीरम् वा एतद्दिनमानः सग्गस्कुरुते यदग्निम् चिनुते यच्चिते वैश्वानरम् जुहोति शरीरमेव सग्गस्कृत्यात्मनाभ्यारोहति तस्मात् तस्य नावद्यन्ति जीवन्नेव देवानप्येति वैश्वानर्यच्चापुरेशमुपदधातीयम् वा अग्निर्वैश्वानरस्तस्यैषाचर्यत्पुरेशमग्निमेव वैश्वानरम् चिनुत येषा वा अग्नेः प्रजातनोर्यद्वैश्वानरः प्रियामेवास्य तनुभवरुन्धे अग्नेर्वै दीक्षया देवा विराजमाप्नुवन्ति स्रोरात्रेर्दीक्षितस्यात् प्रपदा विराजमाप्नोति षड्रात्रेर्दीक्षितस्यात् षड्वादवः संवत्सरः संवत्सरो विराजमाप्नोति दशरात्रेर्दीक्षितस्यात् दशाक्षरा विराजमाप्नोति द्वादशरात्रेर्दीक्षितस्यात् द्वादशमासाः संवत्सरः संवत्सरो विराजमाप्नोति त्रयोदशरात्रेर्दीक्षितस्यात् त्रयोदशमासाः संवत्सरः संवत्सरो विराजमाप्नोति पञ्चदशरात्रेर्दीक्षितस्यात् पञ्चदशमार्धमासश्च रात्रयोर्धमासः संवत्सराप्यते संवत्सरो विराजमाप्नोति सप्तदशरात्रेर्दीक्षितस्यात् द्वादशमासाः पञ्चर्तवः संवत्सरः संवत्सरो विराजमाप्नोति चतुर्विंशतिकं रात्रेर्दीक्षितस्यात् चतुर्विंशतिर्धमासा
संवत्सरः संवत्सरो विराट् विराजमाप्नोति त्रिगुंशतकं रात्रेर्देक्षितस्यात्रिगुंशदक्षरा विराट् विराजमाप्नोति मासं देक्षितस्याद्यो मासः संवत्सरः संवत्सरो विराट् विराजमाप्नोति चतुरो मासो देक्षितस्याच्चतुरो मानेदं मासो वसवो विभरस्ते पृथिवी माजयन् गायत्रीं छन्दोष्टो रुद्रास्तेऽन्तरिक्षमाजयन् दृष्टुभं छन्दो द्वादशादित्यास्ते दिवमाजयन् जगदीं छन्दस्ततो वेदे व्यावृतमगच्छन् श्रेष्ठं देवानां तस्मात् द्वादशमासा भृत्वाग्निं चिन्वेरद्वादशमासाः संवत्सरः संवत्सरोऽग्निस्मित्यस्तस्याहोरात्राण्येष्टकाप्तेष्टकमेनं च नुतेऽथो व्यावृतमेव गच्छति श्रेष्ठकं समानानाम्